सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ऋचः सामान्ययोगुंषि साहि श्रीरमृता सताम्। आदौ संस्कृत परिषदः सर्वे गण्याः मया प्रणम्यन्ते। ये मत्कृते द्वितीयवारम् इमम् अवसरं कल्पितवन्तः। गते वर्षेपि एतादृशः एकः अवसरः आसीत् यत्र औपनिषदाः आख्यायिकाः इति विषयम् उद्दिश्य मया विषयप्रस्तावः अकारि। अस्मिन् वर्षे वेद विकृतिपाठानां विस्तारः इति विषयः अत्र उपन्यस्यते। तत्र आदौ सर्वेषां कृते स्वागतं वन्दनानि च समर्प्यन्ते। मया किञ्चित् पीपीटी कृतमस्ति, तद्वारा विषयप्रस्तावः सुलभाय कल्पते इति मत्वा पीपीटी दृश्यते इति मन्ये। आं महोदय, धन्यवादः। यदि ध्वनेः काचित् समस्या भवति अथवा दर्शनस्य काचित् समस्या भवति, कृपया मां सूचयन्तु। यथाशक्ति तत्र समस्यां निवारयितुं मत्पक्षतः यदि साध्यं प्रयतिष्ये। अवश्यम्। साक्षात् विषयं प्रविशामः। संस्कृते वाङ्मयम् इति शब्दः प्रयुज्यते। साहित्यम् इति शब्दः आधुनिकैः प्रयुज्यते। वाङ्मयम् इति संस्कृतस्य प्राचीनः प्रयोगः। संस्कृतवाङ्मयं प्राधान्येन अपौरुषेयं पौरुषेयम् इति द्विधा विभज्यते। अपौरुषेयं वाङ्मयम् एव वेदपदेन वयं कथयामः। पौरुषेयं वाङ्मयं सर्वाणि शास्त्राणि काव्यानि इत्यादिकं पौरुषेये वाङ्मये अंतर्भवति। तत्र अपौरुषेयं वाक्यं वेदः इति वेदस्य व्याख्यानं कुर्वन्ति। सायणाचार्यास्तु प्रत्यक्षेण अनुमित्या वा यस्तुपायो न बुध्यते एनं विदन्ति वेदेन तस्माद् वेदस्य वेदता इति एकेन सुन्दरेण श्लोकेन वेदव्याख्यानं कृतवन्तः। प्रत्यक्षेण अनुमित्या वा यस्तु उपायः न बुध्यते, यः विचारः प्रत्यक्षेण इन्द्रियार्थसन्निकर्षोत्पन्नेन ज्ञानेन न लभ्यते, अनुमित्या वा अनुमानेनापि प्रमाणेन न उपगम्यः, तादृशः विषयः वेदेन कथ्यते। अथवा यस्मिन् ग्रन्थे एतादृशः विषयः प्रत्यक्ष अनुमानाभ्याम् अगम्यः अपूर्वः व्याख्यानं निष्कृष्टरूपेण कृतमस्ति। पुनरन्यः विभागः पौरुषेयम्। तत्र शास्त्रं काव्यम् इति द्विधा दृश्यते। शास्त्रञ्च कविकर्म च द्वे वर्त्मनि गिरां देव्याः, शास्त्रञ्च कविकर्म च प्रज्ञोद्भवं तयोराद्यं प्रतिभोद्भवम् अन्तिमम् इति
प्रसिद्धं वचः। द्वे वर्त्मनि गिरां देव्याः शास्त्रञ्च कविकर्म च। पौरुषेये विभागे शास्त्राणि भवन्ति, यानि शास्त्राणि प्रज्ञोद्भवं तयोराद्यं प्रज्ञापूरकरूपेण निर्मितानि शास्त्राणि वर्तन्ते। प्रतिभोद्भवम् अन्तिमम् कल्पनाशक्तिम् आश्रित्य यत् यद्वाङ्मयं निर्मितं तत् काव्यम् इति विस्तरेण कथ्यते। तत् कल्पना आधिक्येन काव्यं निर्मितमस्ति। क्रिएटिविटी इति आङ्ग्लभाषायाम् उच्यते। सृजनात्मकशक्तिः, कल्पनाशक्तिः तत्र प्रधाना भवति। अत्र दर्शनशक्तिः प्रधाना भवति। एवं पौरुषेयवाङ्मयम् अपौरुषेयं वाङ्मयम्। अस्माकं तु अपौरुषेयवाङ्मयस्य विषये चर्चा इदानीं प्रवृत्ता अस्ति। वेदपाठः, यदा वयं वेदस्य साहित्यम् अथवा वाङ्मयं पश्यामः, तत्र एका विशेषता अस्माकं दृष्टिगोचरा भवति। जगतीतले समग्रेषु साहित्येषु वेदवाङ्मयम् अतिरिच्य न कोऽपि अन्यः विभागः अथवा अन्यद्वाङ्मयमस्ति यत् अपौरुषेयम् इति पदाभिधेयं भवितुमर्हति। किमर्थम् अपौरुषेयम् इति विषये महती चर्चा वर्तते। तत्र ब्रह्मसूत्रभाष्येऽपि इयं चर्चा विस्तरेण कृता। अन्येषु अपि स्थलेषु मीमांसकैः पूर्वमीमांसकैः अपि अयं विचारः विस्तरेण चिन्तितः वर्तते। तत्र सारम् एव भवतां पुरस्तात् उपन्यस्तुम् इच्छामि। अपौरुषेयम् इति पदेन कः अर्थः अनुसन्धेयः इति चेत्, ऋषीणां ध्यानावस्थायाम् उद्बोधितः सार्वकालिकः सत्यांशः अत्र अपौरुषेय इति पदेन ज्ञातव्यः। तत्र ऋषेः बुद्धिप्रसारः अथवा मनःप्रसारः ईषन्मात्रेणापि न भवति। लौकिकम् उदाहरणम् एकं स्वीकुर्मः। रेडियो इति एकं साधनं यद्वर्तते, तेन साधनेन वयं विभिन्नानि चैनल्स् श्रोतुं शक्नुमः। यदा रेडियो आकाशवाणी निश्चितेन एव प्रकम्पनेन संलग्नं भवति, तदानीमेव तस्य ग्रहणशक्तिः सम्पाद्यते। तथैव योगी अपि, ऋषयः अपि ध्यानावस्थायाम् एतं वेदम् आविष्कृतवन्तः। अतः ऋषयः द्रष्टारः इति उच्यन्ते। तर्हि अग्रिमः प्रश्नः स्यात्, गायत्री मन्त्रस्य विश्वामित्र ऋषिः देवी गायत्री छन्दः सविता देवता इति उच्यते खलु। तर्हि विश्वामित्रः ऋषिः गायत्री मन्त्रस्य सवितृमन्त्रस्य कथं सम्बद्धः इति प्रश्ने जाते। तत्र कथ्यते विश्वामित्र ऋषिः तस्य गायत्री मन्त्रस्य सवितृमन्त्रस्य द्रष्टा न स्रष्टा। स्रष्टृत्वं विश्वामित्रे न वर्तते, किन्तु दर्शनयोग्यत्वं सः इदं प्रथमतया गायत्री मन्त्रं सवितृमन्त्रं ददर्श। अतः एव तन्नाम्नि सः मन्त्रः उच्यते। सर्वस्यापि मन्त्रस्य त्रयः अंशाः भवन्ति, ऋषिः, देवता, छन्दः इति।
कः ऋषिः तस्य मन्त्रस्य द्रष्टा, का देवता तस्मिन् मन्त्रे उपन्यस्ता अथवा सम्प्रार्थिता, तृतीयं किं छन्दः। एवं त्रयः अंशाः सर्वस्यापि वेदभागस्य वेदमन्त्रस्य विशेषतया उच्यन्ते कथ्यन्ते च। एवं सति वेदमन्त्राणां रक्षणं कथं कृतम् इति चेत् अस्माकं पूर्वजैः बहुनिष्ठया वेदस्य संरक्षणं कृतम्। अतः वेदस्य अपरं नामधेयं श्रुतिः इति उच्यते। श्रुतिस्त्री वेद आम्ना यस्त्रयी धर्मस्तु तद्विधिः इति अमरकोशः। नाम गुरुमुखात् शिष्यः श्रुतिद्वारा श्रवणद्वारा वेदम् आत्मसात् करोति स्म। समग्रे जीवने वेदस्य अनुपालनं कृत्वा सम्यक् कण्ठस्थीकरणादिकं कृत्वा स्वशिष्याय बोधयति स्म। एवं गुरुशिष्य परंपरा द्वारा गुरुकुल द्वारा वेदशाखाः संरक्षिताः। वेदशाखानां विषये पतंजलि महर्षेः महाभाष्ये उल्लेखः वर्तते, तत्र विस्तरेण न गच्छामि। 1130 शाखाः आसन् इति महाभाष्ये पतंजलिना उक्तमस्ति। पतंजलि काले अयं प्रकारः वेद अध्ययन प्रकारः एतावन्तः प्रकाराः आसन् इति अवगम्यते। इदानीं वेदस्य 10 शाखाः उपलभ्यन्ते इति वस्तुस्थितिः। तर्हि वेदस्य प्रकारद्वयम् अध्ययन प्रकारद्वयम् अस्माकं दृष्टिपथम् आयाति। कः प्रकारः इति चेत् प्रथमः प्रकारः प्रकृतिपाठः इति उच्यते। प्रकृतिपाठः इत्यस्य आनुपूर्वी यथा अस्ति ताम् एव आनुपूर्वीम् आश्रित्य यदि वेदाध्ययनं क्रियते तर्हि प्रकृतिपाठः इति उच्यते। प्रकृतिपाठे त्रयः विभागाः: संहितापाठः, पदपाठः, क्रमपाठः। एतेषां प्रकृतिपाठानां विषये अग्रे विस्तरेण चर्चा वितन्यते। अपरः प्रकारः विकृतिपाठः इति। विकृतिः इति शब्दस्य पद आनुपूर्विभङ्गः अत्र विकृतिशब्दस्य अर्थः ज्ञेयः। किमर्थं विकृतिपाठस्य पद आनुपूर्विभङ्गार्थः बोध्यः इति चेत् तत्र विकृतिपाठः प्रकृतिपाठ परिरक्षणार्थं केवलं वर्तते, न अन्यत् प्रयोजनम्। विकृतिपाठानां प्रकृतिपाठ परिरक्षणम् एव परमं लक्ष्यं, परमं प्रयोजनम्। तत्र जटामाला शिखारेखा ध्वजो दण्डो रथो घनः इति 8 विकृतयः प्रोक्ताः क्रमपूर्वाः महर्षिभिः। 8 विध विकृतिपाठैः मूलपाठः परिरक्ष्यते। एवं संहितापाठस्य परिरक्षणार्थं पदपाठः प्रवृत्तः, पदपाठस्य परिरक्षणार्थं क्रमपाठः, एतेषां त्रयाणां प्रकृतिपाठानां स्वर आनुपूर्वी संरक्षणार्थं विकृतिपाठाः प्रवर्तन्ते इति स्थितिः। तर्हि संहितापाठस्य किं लक्षणं, किम् उदाहरणं, का आनुपूर्वी इति चिन्तयामः। वयं सर्वे वेदस्य स्थूलं परिचयं प्राप्तवन्तश्चेत् एते सूक्ष्माः अंशाः अत्यन्तं सुलभावगम्याः भवन्ति। लक्षणं भवति। न्यायशास्त्रे
बहुषु शास्त्रेषु लक्षणप्रणयनम् एका पद्धतिः। परसन्निकर्षः संहिता इति पाणिनीय अष्टाध्याय्याम् इदं लक्षणं दृश्यते। उदाहरणमेकं पश्यामः। ओम अग्निमीळे पुरोहितं यज्ञस्य देव मृत्विजं होता आरन् रत्नधातमम् इति ऋग्वेदीया इयं ऋक्। अस्यां ऋचि अस्मिन् ऋग्मन्त्रे एकैकस्य पदस्य एका संख्या दीयते। उदाहरणार्थम् अग्नि इति पदस्य अग्निम् इति प्रथम संख्या, ईळे इति द्वितीय संख्या, पुरोहितम् इति तृतीय संख्या, यज्ञस्य इति चतुर्थ संख्या, देवम् इति पंचम संख्या, अपि च षष्ठ संख्यायां ऋत्विजम् इति एकैकस्य शब्दस्य एकैका संख्या दीयते अवगमनार्थं, सुलभ अवगमनार्थं। यथाक्रमं विना विच्छेदं विना स्वरदोषं यदि अयं मंत्रः पठ्यते तर्हि संहितापाठः इति कथ्यते। संहितापाठे क्रमपूर्वं भवति। मंत्राः अत्र क्रमपूर्वं पठ्यन्ते। यत्र वाक्यस्य समाप्तिः तत्र एव अवरोधः, न अन्यत्र। यदि श्वासः स्वीकर्तव्यः तर्हि मध्ये अवरोधः काल्पनिकः भवितुमर्हति, न तु स्थिरः अवरोधः। एवं संहितापाठस्य स्थूलं स्वरूपं वर्तते। अग्रिमं पदपाठः इति अग्रिमः वर्तते। पदविच्छेदः असंहितः। प्रातिशाख्ये कात्यायनः महर्षिः एवं लक्षणं प्रणिनाय। पदविच्छेदः असंहितः। संहितापाठे मंत्राः वाक्यान्तं यावत् अनवच्छेदं पठ्यन्ते, किन्तु पदपाठे प्रतिपदं विभज्य पाठः क्रियते। उदाहरणार्थम् अग्निम्, ईळे, पुरोहितं, यज्ञस्य, देवं, ऋत्विजं, होतारं, रत्नधातममिति रत्नधातमम् इति अन्तिमं पदम् अस्य मन्त्रस्य अन्तिमं पदम्। पदानुपूर्वीं कृपया पश्यन्तु। प्रथमपदस्य अनन्तरम् एकः विच्छेदः। अग्निम्, ईळे, पुरोहितं, यज्ञस्य प्रत्येकस्य पदस्य अनन्तरम् एकः विरामः दीयते, व्यवच्छेदः भवति। अयं पदपाठस्य क्रमः वर्तते। पदपाठः यदि पदपाठः आत्मसात् क्रियते, संहितापाठे मंत्रे कदाचित् अनवधानवशात्, न बुद्धिपूर्वकम्, अनवधानवशादपि स्वरलोपे जाते पदपाठः तं स्वरलोपम् आपूर्तिं करोति। अतः ये पदपाठिनः ते संहितापाठस्य क्रमं सम्यक् सुष्ठु अवज्ञातुं शक्नुवन्ति, अभिज्ञातुं शक्नुवन्ति। अतः एव पदपाठः अत्यन्तं मुख्यः इति कथ्यते। तृतीयः अत्र क्रमः क्रमपाठः इति। प्रकृतिपाठस्य सरण्याम् अयम् अन्तिमः क्रमपाठः। क्रमपाठस्य लक्षणं किम् इति चेत्, क्रमः स्मृतिप्रयोजनः इति प्रातिशाख्ये कात्यायनः। क्रमेण पदद्वयस्य पाठः क्रमपाठः, योगरूढा संहिता इति उच्यते। पदद्वयस्य पाठः। कृपया पदानुपूर्वीं प्रथमं पश्यन्तु, अनन्तरम् उदाहरणं पश्यामः। प्रथमं द्वितीयम् एकवारं पठ्यते, द्वितीयं तृतीयं अग्रिमे सत्रे,
तृतीयं चतुर्थं, चतुर्थं पंचमं, एकैकं पदं पूर्वतनं पदं विहाय अग्रिमं पदं तेन पदेन सह पठ्यते। अग्निमीळे ईळे पुरोहितं, पुरोहितं यज्ञस्य, यज्ञस्य देवं, देवं ऋत्विजं, ऋत्विजं होतारम्। एवं एकैकस्यापि पदस्य अग्रिमेण पदेन सह संयोगः। अत्र क्रमपाठः। क्रमपाठस्य प्रयोजनं किम् इत्यपि लक्षणप्रणयने बहु स्पष्टमुक्तं। क्रमः स्मृतिप्रयोजनः। स्मृतिः नाम तस्य अवधारणं, मंत्राणाम् अवधारणं स्मृतिः। श्रुतिः, यदा श्रुतिः अस्माकं मनसि दृढं तिष्ठेत् तदानीं क्रमपाठः अत्यन्तं मुख्यः इति अभिप्रायः, अभिसन्धिः। एवं क्रमपाठस्य उपन्यासः अत्र कृतः अस्ति। त्रयाणां पाठानां, प्रकृतिपाठानां मूलं लक्ष्यं वर्तते विनियोगः। संहितापाठः, यज्ञांग अनुष्ठानेषु विनियोगः संहितापाठस्य भवति। पदपाठस्य प्रयोजनं संहितापाठस्य च्युतिराहित्य संपादनं, लोपशून्य संपादनम् इदं प्रयोजनं पदपाठस्य। क्रमपाठस्य प्रयोजनं स्मृतेः क्रमः स्मृतिप्रयोजनः, स्मृतिदृढता संपादनार्थं क्रमपाठः। एवं त्रयः पाठाः अत्र मुख्याः वर्तन्ते। इतः परम् अत्र मया स्वरस्य उल्लेखः न कृतः, कश्चन क्लेशः संवृत्तः इति कारणतः स्वरोल्लेखः न कृतः, क्षन्तव्यः। उदात्त अनुदात्त स्वरिताः इति त्रयः स्वराः सन्ति इति वयं सर्वे जानीमः। स्वरिते दीर्घस्वरितः इति अपरः प्रकारः। एवं उदात्तः अनुदात्तः स्वरितः। उच्चैः उदात्तः, नीचैः अनुदात्तः, समाहारः स्वरितः इति पाणिनीय सूत्राणि। इतः परं विकृतिपाठाः। विकृतिपाठाः अत्यन्तं सूक्ष्माः वर्तन्ते। अतः किञ्चित् अत्र स्थूलरूपेण एव विकृतिपाठानाम् उपन्यासः क्रियते, यतोहि कालस्य संक्षेपात्। जटामाला शिखारेखा ध्वजो दण्डो रथो घनः, अष्टौ विकृतयः प्रोक्ताः क्रमपूर्वाः महर्षिभिः। अष्टौ विकृतिपाठाः अत्र प्रसिद्धाः। अष्टौ विकृतयः क्रमपूर्वाः भवन्ति। तासु जटा दण्ड संज्ञके मुख्ये। जटा पाठः, दण्ड पाठः, एवं एतौ द्वौ पाठौ यद्यपि अष्टौ पाठाः वर्तन्ते, एतयोः द्वयोः पाठयोः अवगमनेन सर्वे पाठाः बुध्यन्ते, बोध्यन्ते इति अत्र विचारः। यतः एताभ्याम् एव अन्याः विकृतयः सम्भवन्ति। जटायाः तत्र अग्रे उच्यते, तत्र जटां शिखां तथा दण्डं दण्डं एकक्षणं तत्र जटां शिखा अनुसरति। शिखापाठः जटापाठम् अनुसरति। दण्डपाठम् एते चत्वारः पाठाः, माला, रेखा, ध्वज, रथ, एते चत्वारः पाठाः दण्डपाठम् अनुसरन्ति। घनस्तु दण्ड जटा दण्डौ अनुसरति। एवं मूलरूपेण विकृतिपाठानाम् अवगमनार्थं जटापाठः, दण्डपाठः स्पष्टम् अवगन्तव्यः भवति। एतस्मिन् विषये अत्र मम मित्रवरस्य
डॉक्टर नटेशवर्यस्य उपकारः अत्र विशेषेण स्मर्यते, यः एतस्य अपरूपस्य विषये मह्यं बहु सहकृतवान् मम PhD कार्यनिमित्तम्, अतः सविनयं तस्य स्मरणं क्रियते। अग्रिमः भवति पञ्चसन्धयः। लक्षणानि एवं कथ्यन्ते। पंचसन्धि विषये अत्र क्रमः, उत्क्रमः, व्युत्क्रमः, अभिक्रमः, संक्रमः इति पंचसन्धीनाम् उल्लेखः। एते पंच एव सन्धयः विभिन्नैः प्रकारैः, आङ्ग्लभाषायां परमुटेशन एंड कॉम्बिनेशन इति उच्यते खलु, विभिन्नैः प्रकारैः एते पंचसन्धयः अष्टसु विकृतिषु उपलभ्यन्ते। उदाहरणं पश्यामः। अग्निमीळे इति क्रमः। उत्क्रमः इत्यस्य द्वितीयपदस्य द्विवारं कथनम्। ईळे ईळे इति द्विवारं कथनम्। व्युत्क्रमः, व्युत्क्रमः नाम विरुद्धः क्रमः। द्वितीयं पदं प्रथमम् उच्चार्य प्रथमं पदं द्वितीयम् उच्चार्यते। ईळे अग्निम्। अभिक्रमः पुनः प्रथमपदस्य द्विवारम् उच्चारणम्। अग्निम् अग्निम्। संक्रमः अग्निमीळे। वस्तुतः एते पंचक्रमाः यदि सूक्ष्मतया अवलोक्यन्ते तर्हि क्रमस्य संक्रमेण सह अभेदः दृश्यते। क्रमः एव संक्रमः, किन्तु यथा अत्र क्रमस्य आरम्भः यथा भवति अन्ते अपि तथैव भवेत्। उदाहरणार्थं न्यायशास्त्रे अपि अयमेव क्रमः आदृतः। परार्थानुमानं प्रतिज्ञा उदाहरण उपनय निगमन, प्रतिज्ञा उदाहरण हेतु महोदय, प्रतिज्ञा हेतु क्षन्तव्यः। प्रतिज्ञा हेतु उदाहरण उपनय निगमन। प्रतिज्ञावाक्यमेव निगमनवाक्यं भवति, तथैव अयं क्रमः एव संक्रमः भवति। अयं क्रमः, अयं पद्धतिः वेदे अपि अस्ति, शास्त्रे अपि अस्ति। उपक्रमोपसंहारौ अभ्यासापूर्वता फलम् अर्थवादोपपत्ति च लिंगं तात्पर्य निर्णये। तत्रापि अयमेव सूक्ष्मतया यदि अवलोक्यते, आदौ या प्रतिज्ञा क्रियते सा एव प्रतिज्ञा अन्ते उपसंह्रियते। एवं चक्रवत् प्रतिज्ञायाम् आरब्धायाम् अग्रे प्रतिज्ञा हेतु उदाहरण उपनय निगमन, एवं चक्रवत् विषय उपन्यासः यत्र आरब्धं तत्रैव पर्यवसानम् इति शास्त्रेषु अपि, न्यायादिशास्त्रेषु अपि अयं क्रमः उपलक्ष्यते। उदाहरणं पश्यन्तु। अग्निमीळे इति उदाहरणम् अत्र पञ्चवाक्यानां कृते दत्तमस्ति। वयं किञ्चित् अग्रे सरामः। अत्र जटापाठः। जटापाठस्य लक्षणम्। अनुलोम विलोमाभ्यां त्रिवारं हि पठेत् क्रमं, विलोमे पदवत् संधिः, अनुलोमे यथाक्रमम्। क्रमे यथोक्ते पदजातमेव द्विरभ्यसेत् उत्तरम् एव पूर्वम्, अभ्यस्यतु पूर्वञ्च तथोत्तरे पदे अवसानम् एवं हि जटा अभिधीयते। एतस्य श्लोकस्य सारः जटापाठो नाम अनुलोमः, अनुलोमस्य अनन्तरं विलोमः, विलोमादूर्ध्वम् अनुलोमः।
पुनश्च तत्र फक्किकान्तर्गतत्वेन अनुलोमस्य विलोमस्य स्मारणं कृतमस्ति। अनुलोमः नाम एकं द्वे, विलोमः नाम द्वे एकं, क्रमः व्युत्क्रमः भवति। अग्निमीळे ईळे अग्निम् अग्निमीळे इति अयं जटापाठः। इतः परं अत्र मालापाठः, मालायां द्वौ भेदौ पुष्पमाला क्रममाला इति। क्रममालायाः अत्र लक्षणं पश्यामः। ब्रूयात् क्रमविपर्यासौ अर्धर्चस्य आदितः अन्ततः अन्तञ्च आदिं नयेत् एवं क्रममाला इति गीयते। उदाहरणेन इतोपि स्पष्टं भवति। अत्र मया विभागद्वयं कृतमस्ति। अग्निमीळे ऋत्विजमिति ऋत्विजम्, ईळे पुरोहितं देवमृत्विजं, पुरोहितं यज्ञस्य। तत्र संख्यां यथाक्रमं कृपया दृश्यताम्। संख्या दृश्यताम्। प्रथमपदं द्वितीयपदम् आदौ पठ्यते, अनन्तरं ऋत्विजमिति ऋत्विजं। यदा मन्त्रस्य अन्तिमं पदं भवति तस्य अन्तिमपदस्य द्विवारम् उच्चारणं क्रियते पदान्त्य सूचनार्थम्। ऋत्विजमिति ऋत्विजं, पुनश्च आदितः ईळे पुरोहितं द्वितीयं तृतीयं, तत्र अन्तिमात् देवं ऋत्विजं नाम पंचमं षष्ठं पदं तत्र पठ्यते। मया अपरस्मिन् भागे संख्या प्रदर्शिता, पूर्वस्मिन् भागे मन्त्रस्य क्रमः प्रदर्शितः। कृपया उभयमपि सममेव नेतव्यं भवति। पुरोहितं यज्ञस्य तृतीयं चतुर्थं पदम्, अपरस्मिन् भागे चतुर्थं पञ्चमं पदं। नाम एकस्मिन् एव मन्त्रपठने पूर्वस्मात् उत्तरं प्रति उन्नयनम्, उत्तरस्मात् पूर्वं प्रति उन्नयनम्, उत्तरात् पूर्वं प्रति उन्नयनम्। एवं क्रमः मालापाठः इति उच्यते। अस्य क्रमस्य अध्ययनम् अत्यन्तं क्लेशकरमस्ति। विकृतिपाठानां अध्ययनम् इदा अत्यन्तं क्षीयमाणमस्ति, यतः तत्र क्लेशबाहुल्यम् एकं कारणं। द्वितीयं कारणं विकृतिपाठस्य समग्रविकृतिपाठानां पुस्तकसहित अध्ययनं बहुषु स्थानेषु दृश्यते। आधिक्येन घनपाठस्य अध्ययनं, केषुचिन् मन्त्राणां घनपाठस्य अध्ययनम् इदानीं प्रसिद्धमपि अस्ति। एतेषां सर्वेषां विकृतिपाठानां मनसि धारणं प्राचीनाः कुर्वन्ति स्म। आजीवनं वेदस्य कृते एव स्वजीवनं यापयन्ति स्म। तादृशाः निष्ठावन्तः आसन् अस्माकं पूर्वजाः। येषां श्रमेण वयम् इदानीं वेदस्य दशाधिकशाखानां प्राप्तिं कुर्वन्तः स्मः, लब्धवन्तः स्मः। अन्यथा वेद विकृतिपाठस्य अभावे, वेद विकृतिपाठानां आविष्करण अभावे प्रायेण एतावान् बृहद् वेदराशिः अस्माकं हस्तगतं परम्परागतं न स्यात् इति समेषां विदुषाम् अभिप्रायः। अतः काले गते सत्यपि वेदस्य पाठाः यथाक्रमं यथास्वरं
तथैव पठ्यते। तत्र भेदः वा लोपः वा त्रुटिः त्रुटेः वा अवकाशः ईषन्मात्रेणापि न स्यात्। एते विकृतिपाठाः तत्र मालायाः अयं विशेषः वर्तते। आदितः एकैकं आदितः पदद्वयं स्वीकृत्य अन्ततः अपि पदद्वयं पाठ्यते। आदितः पदद्वयम् अन्ततः पदद्वयम् एवं व्युत्क्रमेण माला यथा उभयतः मालायाः प्रसारः भवति तथैव अत्र वेदमन्त्राणां शब्दानां विशेषतः गतिः द्रष्टुं शक्या। पुष्पमाला माला मालेव पुष्पाणां पदानां ग्रन्थिनी हि सा आवर्तन्ते त्रयस्तस्यां क्रमव्युत्क्रम संक्रमाः। जटातः पुष्पमाला भवति तत्र प्रतिपदं विरामः इतिकारश्चेति विशेषः। इतिकारः नाम इति शब्दः। कार इति पदं शब्दवाचि भवति अथवा पदवाचि भवति। व्याकरणशास्त्रे अकारः इकारः ककारः इति प्रयुज्यते खलु, तथैव अत्र इतिकारः इति शब्दः। केचिच्च पुष्पमालायाम् इतिकारं पदसन्धिस्थाने अपि वदन्ति, यथा ईळे अग्निम् इति ईळे अग्निम् इत्यादि। पदसन्धिस्थाने यत्र पदयोः सन्धिः भवति तत्रापि इतिकारस्य प्रयोगः कैश्चित् क्रियते। इयं पुष्पमाला भवति। क्रममाला पुष्पमाला इति तत्र द्विधा प्रयोगः। अग्निम् ईळे ईळे अग्निम् अग्निमीळे इति शब्दः अत्र पदद्वयानन्तरम् इति शब्दः प्रयुज्यते। सः एकः विशेषः पुष्पमालायाम्। ईळे पुरोहितं पुरोहितम् ईळे ईळे पुरोहितमिति। तत्र इति शब्दः यत्र श्रूयते तत्र पुष्पमाला इति अवगन्तव्यं भवति। अन्यथा अयं क्रममाला स्वरूपः एव वर्तते इति अनर्थान्तरं। विशेषराहित्यं क्रममालया सह। अत्र आनुपूर्वी दर्शिता अग्निम् ईळे ईळे अग्निम् अग्निमीळे इति। एवं सर्वत्र इति शब्दः विरामसूचकः इति शब्दः वर्तते। अग्निमीळे पुरोहितम् इति वाक्यं। वाक्यान्ते द्विवारं सः एव शब्दः मुहुर्मुहुः पठ्यते। अग्निमीळे पुरोहितं पुरोहितमिति पुरोहितं। तत्र पुरोहितशब्दः वाक्यस्य अन्तिमः घटकः, अतः सः शब्दः द्विरुक्तिः, तस्य शब्दस्य द्विरुक्तिः भवति। तथैव यज्ञस्य देवं ऋत्विजं ऋत्विजमिति ऋत्विजं। तत्र ऋत्विजम् इति वाक्यस्य अन्तिमं पदम्, अतः ऋत्विजपदस्य द्विरुक्तिः। यत्र यत्र पदस्य द्विरुक्तिः तत्र तत्र वाक्यस्य अन्तिमत्वम् अवगम्यते। एवम् अस्माकं पूर्वजाः बहुषु क्रमेषु वेदस्य मूलपाठस्य रक्षणेन सह स्वरदोषः यथा न स्यात् तथा एतान् विकृतिपाठान् सृष्टवन्तः इत्यत्र न कोऽपि सन्दोहः। शिखापाठस्य लक्षणं पदोत्तरां जटाम् एव शिखाम् आर्याः प्रचक्षते। अत्र शिखापाठे पश्यन्तु। अग्निमीळे ईळे अग्निम् अग्निमीळे पुरोहितम् ईळे पुरोहितम् ईळे पुरोहितम्
ईळे पुरोहितं यज्ञस्य। अत्र प्रथमं द्वितीयं पदानुपूर्वीं कृपया पश्यन्तु। प्रथमं द्वितीयं, द्वितीयं प्रथमं, पुनश्च प्रथमं द्वितीयम्, अन्तिमं पदं तृतीयपदं यदस्ति वाक्यस्य अन्तिमं पदं तत्पदम् एकवारं पठ्यते। अनन्तरं तथा तदुत्तरं तृतीयं द्वितीयं, तृतीयं तृतीयं, द्वितीयं द्वितीयं, तृतीयम् इति तत्र व्यवच्छेदः भवति। शिखापाठे पदोत्तरं जटामेव शिखाम् आर्याम्, एकस्य पदस्य अनन्तरं तृतीयपदस्य उल्लेखः भवति। उदाहरणार्थम् एकं द्वयं, द्वितीयम् एकम्, एतत् समनन्तरं प्रथमं द्वितीयं तृतीयं। सो 1 + 2, 2 + 1, 1 + 2 + 3, नवः पदः, नवः शब्दः अत्र स्वीक्रियते, नवं पदं स्वीक्रियते। तदुत्तरं द्वितीयं तृतीयं, तृतीयं द्वितीयम्, अनन्तरं द्वितीय तृतीय चतुर्थम्। सो तदर्थमेव मया अत्र बोल्ड किञ्चिदिव बोल्ड कृतमस्ति। पुरोहितम् इति तृतीयं पदं, तथैव यज्ञस्य इति चतुर्थं पदं, देवम् इति पञ्चमं पदं। ते शब्दाः, तानि पदानि अत्र किञ्चिदिव बोल्ड रूपेण स्थापितानि सुलभावगमनार्थम्। अयं शिखापाठः। शिखापाठस्य अत्र लक्षणं क्रमात् क्रमात् द्वित्रिचतुष्पञ्च पदक्रमम् उदाहरेत्, पृथक् पृथक् विपर्यस्य रेखाम् आहुः पुनः क्रमात्। अग्निमीळे, अत्र पदद्वयं, प्रथमं पदद्वयं स्वीक्रियते। अग्निमीळे, ईळे अग्निम्, अग्निमीळे इति द्वयोः पदयोः यथाक्रमं पाठः, व्युत्क्रमेण पाठः, पुनः यथाक्रमं पाठः। तदुत्तरं पदत्रयस्य ईळे पुरोहितं यज्ञस्य इति त्रयः शब्दाः, त्रीणि पदानि स्वीक्रियन्ते। यज्ञस्य पुरोहितं ईळे व्युत्क्रमेण, ईळे पुरोहितं यज्ञस्य यथाक्रमं पाठः। पदचतुष्टयस्य पुरोहितं यज्ञस्य देवं ऋत्विजं, ऋत्विजं देवं यज्ञस्य पुरोहितं, पुरोहितं यज्ञस्य देवं ऋत्विजम् इति चतुष्पदानां यथाक्रमं व्युत्क्रमं यथाक्रमं पाठः। एवं पंचपदा, एवं पदद्वयस्य, पदत्रयस्य, पदचतुष्टयस्य यथाक्रमं व्युत्क्रमं पुनश्च यथाक्रम पाठः यः वर्तते सः अत्र विशेषः। द्वितीयम् उदाहरणमपि अत्र दर्शितमस्ति। समयस्य अभावात् किञ्चित् अग्रे गम्यते। अत्र आनुपूर्वी दर्शिता 1 + 2, 2 + 1 and 1 + 2 पदद्वयस्य। पदत्रयस्य विषये 2 + 3 + 4, 4 3 2, again 2 3 4। पदचतुष्टयस्य 3 4 5 6, 6 5 4 3, 3 5 4 6। एवं शब्दानां प्रत्येकं शब्दः, प्रत्येकं पदम् अत्र न विस्मरेत्। वारं वारं बहुभिः प्रकारैः अस्माकं पूर्वजैः मूलपरिरक्षणार्थम् एते सर्वे विकृतयः चिन्तिताः, अनुष्ठिताः च। एकक्षणम्। अग्रिमं ध्वजपाठः इति। ब्रूयात् आदेः क्रमं सम्यक्, अन्तात्
उत्तरात् अन्तात् उत्तारयेत यदि वर्गे च ऋचि च यत्र पठनं सः ध्वजः स्मृतः। ध्वजपाठस्य प्रथमं वयम् आनुपूर्वीं पश्यामः। ध्वजपाठस्य आनुपूर्वी 1 + 2 2 + 1 1 + 2 2 + 3 3 2 1 प्रथमं पदद्वयस्य यथाक्रमम् अनन्तरं व्युत्क्रमेण पुनश्च प्रथम द्वितीय पदयोः द्वितीय तृतीय पदयोः यथाक्रमं तत्र व्युत्क्रमेण तृतीय द्वितीय प्रथम पदानां पाठः। तथैव प्रथम द्वितीय पदयोः द्वितीय तृतीय पदयोः तृतीय चतुर्थ पदयोः क्रमः। अन्ते तृतीय पदेन सह अयं इदं वाक्यं परिसमाप्यते इति कारणतः तृतीय पदं पुनरुच्चार्यते। अग्रे व्युत्क्रमेण पाठः चतुर्थं तृतीयं द्वितीयं प्रथमम् एवं क्रमेण यदि पाठः क्रियते सः ध्वजपाठः इति उच्यते। वयं पुनः उदाहरणं प्रति आगच्छामः। अग्निमीळे रत्नधातममिति रत्नधातमम् ईळे पुरोहितं होतारं रत्नधातमं पुरोहितं यज्ञस्य ऋत्विजमिति ऋत्विजं पुरोहितमिति पुरोहितं। तत्र पुरोहितम् इति वाक्यान्तं पदम्, अतः तद् वाक्यान्तं पदं द्विरुच्यते। एवं ध्वजपाठस्य विशेषः वर्तते। अत्र विशेषः ध्वजपाठस्य क्रमः अंकैः प्रदर्शितः। यथा मन्त्रस्य एकैकस्य एवं ध्वजः भवति तथा 5 6 7 मन्त्रसङ्ख्याकस्य वर्गस्य अपि एव ध्वजः भवति। तत्र वर्गादिस्थितस्य पदद्वयस्य वर्गान्त्यस्थितेन पदेन द्विरुक्तेन इतिकार सहिता इव च सम्बद्धः ज्ञातव्यः। यथा अग्निमीळे आगमत इत्यादि गमत इति प्रथमस्य वर्गस्य ध्वजः बोद्धव्यः। पूर्वतनम् एकवारं पुनश्च पश्यामः। आदौ क्रमः अन्तात् उत्तारणम्। अन्तात् उत्तारणं भवति। आदितः क्रमः यथाक्रमं पठ्यते। अयं ध्वजपाठस्य विशेषः। इतिकारः अपि अत्र पुनः योज्यते इति लक्षणम्। पदानुपूर्वी अस्माभिः पूर्वं दृष्टा वर्तते। रथपाठः पादशः अर्धर्चशः वा अपि सहोक्त्या दण्डवद्रथः। रथस्त्रिविधः द्विचक्रः त्रिचक्रः चतुश्चक्रः चेति। तत्र द्विचक्रो रथः अर्धर्चशः भवति। त्रिचक्रस्तु रथः प्रतिपादे समान पदसंख्यायुक्तस्य गायत्री छन्दस्कस्य एव मन्त्रस्य भवति। गायत्री छन्दसि त्रयाणां पदानां तत्र योगः संभवति इति कारणतः तत्र त्रिचक्ररथः संभवति। गायत्री छन्दसि त्रिचक्ररथः संभवति। चतुश्चक्रः रथः तु पादशः एव भवति।
ओषधयः संवदन्ते सोमेन सह राज्ञा इति षट्पदात्मकः अयं मन्त्रः। अत्र पूर्वार्धः उत्तरार्धः द्रष्टव्यः। संख्यां प्रथमं वयं पश्यामः। पूर्वार्धः कथं भवति? यथाक्रमम्। उत्तरार्धः अपि यथाक्रमं भवति। प्रथम एकपात् कल्प क्रमः, पुनश्च व्युत्क्रमः, द्वितीयं प्रथमं पुनश्च द्वितीयम् एकं, द्वितीय उद्विपात् कल्पः, प्रथमं द्वितीयम्, अपि च उत्तरार्धे पुनश्च प्रथमं द्वितीयं, द्वितीय उद्विपात् कल्पः, द्वितीयं तृतीयं, पुनश्च अत्रापि द्वितीयं तृतीयं, व्युत्क्रमे तृतीय द्वितीय प्रथमानां मंत्राणां शब्दानाम् अत्र योगः भवति। वयम् एकम् उदाहरणं पश्यामः। पूर्वस्मिन् अपि भागे उदाहरणानि दृष्टानि सन्ति। पूर्वार्धः कथं भवति? ओषधयः सम्। उत्तरार्धः यस्मै कृणोति। यस्मै कृणोति इति शब्दः अत्र द्रष्टव्यः। द्वितीय मंत्रस्य अथवा द्वितीय वाक्यस्य प्रथम पदद्वयं यस्मै कृणोति इति प्रथम पदद्वयम्, ओषधयः सम् इति प्रथम वाक्यस्य पदद्वयम्। ओषधयः सम् यस्मै कृणोति नाम अत्र वाक्यद्वयस्य सममेव उल्लेखः, सममेव पाठः भवति। ओषधयः सम्, समोषधयः, ओषधयः सम्। अयम् एकः नाम प्रथम वाक्यस्य शेषः, किन्तु प्रथम वाक्यस्य शेषेण सह द्वितीय वाक्यस्यापि शेषः यथाक्रमं स्वीक्रियन्ते। ओषधयः सम् इति प्रथम वाक्यस्य पदद्वयं, द्वितीय वाक्यस्य पदद्वयं यस्मै कृणोति। इदानीं व्युत्क्रमः प्रथम वाक्यस्य समोषधयः कृणोति यस्मै, द्वितीय वाक्यस्यापि व्युत्क्रमः। नाम यः द्विचक्ररथपाठकः भवति सः वाक्यद्वयम् अपि मनसि संस्थाप्य सर्वान् अपि शब्दान् यथाक्रमं संस्मरेत्, तदानीमेव द्विचक्ररथपाठः सम्भवति। हरि ओम्। अस्तु, अग्रे गच्छामः। किञ्चित् द्विचक्ररथपाठः, तत्र घनपाठः अन्तिमः। घनस्तु चतुर्विधः, घनः घनवल्लभश्च तौ च प्रत्येकं द्विधा भवतः। घनः द्विधा भवति, घनवल्लभः द्विधा भवति। इदानीं बहुषु वेदपाठशालासु, बह्वीषु वेदपाठशालासु, मठेषु च घनपाठस्य क्रमः दृष्टः वर्तते। केषुचित् स्थानेषु जटापाठः अपि अभ्यस्यते, किन्तु अन्ये पाठाः अत्यन्तं विरलतया एव परिरक्ष्यन्ते। घनपाठः विकृतपाठस्य विशेषः। तत्र बहुषु कार्यक्रमेषु घनपाठस्य उपन्यासं कुर्वन्ति, घनपाठस्य मंत्रोद्घोषं कुर्वन्ति। वस्तुतः घनपाठः मूलस्य प्रकृतिपाठस्य परिरक्षणार्थम् एव विनियोक्तव्यः इति स्थितिः। किन्तु अयं घनपाठः श्रवणरमणीयः भवति इति कारणतः ये श्रद्धालवः तेषां कृते श्रवणरमणीयता सम्पादनार्थमपि अयं घनपाठः उपन्यस्यते। अपरं च प्रयोजनं घनपाठस्य विकृतिपाठस्य श्रवणार्थम् एकः अवसरः इति कृत्वा घनपाठः बहुषु सन्दर्भेषु
उद्घुष्यते, किन्तु तत्र घनपाठस्य उद्घोषः न वेद विहित कर्म अनुष्ठानस्य अंगभूततया क्रियते इति विशेषः। प्रथमः घनः अन्तात् क्रमं पठेत् पूर्वम् आदिपर्यन्तम् आनयेत्, आदिक्रमं नयेदन्तं घनम् आहुः मनीषिणः। पूर्वार्धस्य उदाहरणं पश्यामः। उदाहरणात् पूर्वं संख्याक्रमं पश्यामः। संख्याक्रमः व्युत्क्रमेण अस्ति। 66564533342312। पूर्वार्धस्य अन्तात् आदिपर्यन्तं नाम एवं क्रमः भवति। उत्तरार्धस्य अन्तात् आदिपर्यन्तं कथं भवति? 8 and 7 उदाहरणम् एकं पश्यामः। ऋत्विजमिति ऋत्विजं देवं ऋत्विजं यज्ञस्य देवं पुरोहितमिति पुरोहितं। यत्र समासः तत्र समास विच्छेदः अपि क्रियते। पुरोहितं यज्ञस्य ईळे पुरोहितम् अग्निम् ईळे। अयम् एकः घनपाठस्य प्रकारः। घनस्य चतुर्विध प्रकाराः अत्र उल्लिख्यन्ते। घनपाठस्य एकः प्रकारः केवलम् अस्माकं परिचयार्थं दर्शितः। समयस्य क्लुप्ततायाम् अयं विचारः बहु संक्षेपेण प्रदर्शितः। मम PhD विषयस्यापि लर्निंग सिस्टम इन एन्शियंट संस्कृत इति मम PhD विषयः, विद्यावारिधि विषयः। तत्र एते विचाराः विस्तरेण उपन्यस्ताः सन्ति। ये जिज्ञासवः ते तत्र द्रष्टुम् अर्हन्ति। शोधगंगा इति तत्र वेबसाइट वर्तते, तस्मिन् एते विचाराः अपि द्रष्टुं शक्यन्ते। पुनश्च सर्वेभ्यः हार्दाः प्रणतिततयः समर्प्यन्ते। संयोजकेभ्यः आयोजकेभ्यः विशेषेण अहं धन्यताम् आविष्करोमि, कृतज्ञताम् आविष्करोमि। धन्यवादः महोदय। धन्यवादः महोदय। ये केऽपि प्रश्नाः सन्ति चेत् अथवा जिज्ञासा अस्ति चेत् प्रष्टुमर्हन्ति। न सन्ति वा? ओके। ओके। वेद विकृति पाठाः यतोहि बहुत्र घनपाठः श्रूयते, किन्तु अन्ये पाठाः इदानीं तु महोदयेन उक्तरीत्या अन्ये पाठाः तथा न इदानीं न अभ्यसन्ति। तथापि घनपाठः अधिकतया श्रूयते, यतोहि उपनयनादि विवाहादि कार्यक्रमेषु सदस्येषु घनपाठस्य तत्र वयं तत्र वेदश्रुतिं वेदघोषं शृणुमः। किन्तु तत्र तल्लक्षणं कथं भवति इत्यादि विशेषान् तत्रापि कुत्रापि एते एतादृश विषयेषु ग्रन्थाः अत्यन्तविरलतया सन्ति। अतः तत्र विस्तृतः अयं विषयः। तं विषयं तत्र सम्यक् रूपेण PPT कृत्वा यदि दर्शनेन अस्माकं श्रोतव्यः इति वर्तते, तथापि नाम श्रवणपुरस्सरं दर्शनमपि भवति चेत् तर्हि अत्यंत सुलभतया अवगन्तुं वयं शक्नुमः। अतः एवं PPT रूपेण सर्वे विषयाः 8 विकृतिपाठान् सम्यक् तया
तत्र उदाहरणपुरस्सरं यदि मन्त्रः नास्ति चेत् मन्त्रस्य विनियोगः लक्षणं यदि केवलं लक्षणमेव वयं जानीमः तर्हि तत्र लक्ष्यमपि भवेत् यतोहि उदाहरणपुरस्सरं सर्वेषां विकृतिपाठानां लक्षणपुरस्सरं लक्षणं लक्ष्यञ्च प्रदर्शितवन्तः डाक्टर् आर् सुरेश महोदयाः एतेभ्यः संस्कृतपरिषत्पक्षतः एवं सभापक्षतः कार्तज्ञं विनिवेदयामि एवमेव अत्र उपस्थितेभ्यः सर्वेभ्यः संस्कृत पण्डितेभ्यः संस्कृत अनुरागिभ्यः श्रोतृभ्यः सर्वेभ्यः अपि संस्कृतपरिषत्पक्षतः एवं सभापक्षतश्च धन्यवादान् वितरामि। शान्तिमन्त्रेण सभामिमां समापयामः। इतोपि अस्माकं निदेशकमहोदयाः नागताः महोदय ओके तत्र सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। नमस्ते। धन्यवादः महोदय। धन्यवादः महोदय।